सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ओ शान्तिः ॐ शान्ति शान्ति अधपुरुषो ह वै नारायणो कामयत प्रजाः सृजेति नारायणाप्राणो जायते मनःसर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणाद् ना ब्रह्मा जायते नारायणा ना रुद्रो जायते नारायणादिन्द्रो ना जायते नारायणात् ना प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या ना रुद्रावसवः सर्वाणि च छन्दागुंसि नारायणादेव ना समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अधनित्यो नारायणः ब्रह्मानारायणः नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावापृथिव्याौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातशुद्धो शुद्धो देव एको नारायणः न द्वितीयो अस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ॐमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमझेति अनपब्रुवः सर्वमायुरेति विन्दते रायस्पोषं गौपथ्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेदा प्रत्यगानन्दम् ब्रह्मपुरुषम् प्रणवस्वरूपम् अकार उकारमकार इति ताने कदा समभरत्तदेतदोमिति यमुक्त्वामुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनम् तदिदावन्मात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणम् कारण रूपमकार परब्रह्म एतदधर्व शिरोयोधीते प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायमधीयानो दिवसकृतं पापन्नाशयति मार्ध्यन्दि नमादित्य अभिमुखो धीयानः पंचपातकोपपातकः प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ॐ सहनाभवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै